75th दशकं। प्रातः सन्त्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लतूर्येः सङ्घे राज्ञां च मञ्चान् अभिययुषिद्गते नन्दगोपेऽपि धर्म्यं कंसे सौदाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् पापिष्ट आपेहि मार्गात् धृतम् इति वचसा निष्ठुरबुद्धबुद्धेः अम्बष्टस्य प्राणोदाधिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोऽथ गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयथास्त्वं चरणभुवि पुनः निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनः एव धावन् गजेन्द्रं क्रीडन् आपत्य भूमौ पुनरपि पततः तस्य दन्तं सजीवं मूलात् उन्मूल्य तन्मूलगमहितमहा मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशयति गृह्णानां दन्दमंसे युतमथ हलिना रङ्गमङ्गाविशल्तं त्वां मङ्गल्याङ्गभङ्गीरभसहृदमनो लोचना वीक्ष्य लोकाः हं हो धन्यो नु नन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्ये क्षणाः स्मस्त्रिजगति वयं एवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनैः तावदा वेदितो अभूः दृष्ट्वाथ त्वां तदेदं प्रथमम् उपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसम् अभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामां चाभिभेदे झटझटितिमितो मुष्टिपादादिरूक्षम् उत्पादापादनाकर्षण विवितरणान् आसतां तत्र चित्रं मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् हादिकष्ठं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितम् इति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मण विगालदसं पोथयामासिथोर्व्यां पिष्टोऽभून् मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैः दधावे कंसः संभार्य तूर्यं खलमतिरविदन्
कार्यमार्यान् पितृन्तान् आहन्तुं व्याप्तमूर्तेः तव समशिषत् दूरम् उत्सारणाय पृष्टो दुष्टोक्तिभिः त्वं गरुड इव गिरिं मञ्चन् उदञ्चत् खड्गव्या वल्गसङ्ग्रहम् अपि च हठात् प्राग्रहीरौघ्रसेनीं सद्यो निष्पिष्टसन्धिं भुवि नरपतिम् आपात्य तस्योपरिष्टात् त्वयि आपात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमः तदानीं सततमभिभिया त्वद्गतात्मा सभेजे सायुज्यं त्वद्वधोत्था परमपरमियं वासनाकालनेमेः तद्भ्रातृनष्टपिष्टा द्रुतमथ पितरौ सल्लमुन् उग्रसेनं कृत्वा राजानम् उच्चैः यदुकुलम् अखिलं मोदयन् कामदानैः भक्तानाम् उत्तमं च उद्धवम् अमरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान्। 76th दशकं गत्वा सान्दीपनम् अथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनात् आहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरम् अगानादयन् पाञ्चजन्यम् स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोः उद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यामि त्वन्माहात्म्यप्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहु सरमयामास नन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवत् अनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा च येनं त्वद् उपमलसद्वेषभूषाभिरामं स्मृत्वा तव विलसितान् उच्चकैः तानि वृद्धालापाः कथमपि पुनः गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदाम् अपि अलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा
रासक्रीडा लुलितललितं विश्लथन् केशपाशं मन्दोद्भिन्न श्रमजलगणं लोभनीयं त्वदङ्गं कारुण्याब्धे सुकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदनत्वत्प्रियाः त्वां विलेपुः एवं प्रायैः विवशवचनैः आकुला गोपिकाः ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः भूयस्ताभिः मुदितमतिभिः त्वन्मयीभिः वधूभिः तद्वार्ता सरसमनयत् कानिचित् वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वत्वार्तैव प्रसरति मिथः सैव चोत्स्वापलापाः चेष्टाः प्रायः त्वत् अनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयात् उद्धवो अयम् राधाया मे प्रियतमम् इदं प्रियैवं ब्रुवीति त्वं किं मौनं कलयसि सखे मानिनि मत्प्रियैव इद्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थं वादैः अरमयदयं त्वत्प्रियाम् उत्पलाक्षीम् एष्यामिद्राग् अनुपगमनं केवलं कार्यभारात् विश्लेषे अपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वः स्यात् इति तव गिरा सोऽकरोन् निर्व्यथाः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलम् उपगतं गोकुलात् उद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयौघात्